श्रीगुरुभ्यो नमः। उक्तं चैतच्चतुर्दशसूत्रव्याख्यायां नन्दिकेश्वरकृतकाशिकायां नन्दिकेश्वरः इति कश्चन तेन कृतस्य ग्रन्थस्य काशिका इति नाम। नन्दिकेशकाशिका नन्दिकेश्वरकाशिका इति अस्ति। सा च का इति पृष्टे चतुर्दशसूत्रव्याख्या। चतुर्दशसूत्राणि माहेश्वराणि सन्ति किल, केवलम् एतेषामेव व्याख्या। तत्र एतद् उक्तं चैतत् चतुर्दशसूत्रव्याख्यायां नन्दिकेश्वरकृतकाशिकायां वृत्तावसाने नटराजराजो ननादढक्कां नव पञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। नटराजः इत्युक्ते स एव, परन्तु नटानां राजा नटराजः इत्युक्ते लोके विद्यमानः उत्तमः नटः, तेषामपि राजा शिवः। किम् अकरोत्? नृत्त अवसाने स्वकीयनृत्तस्य अन्तिमसमये नवपञ्चवारं ढक्कां ननाद, नववारं पञ्चवारं च मिलित्वा तावत् 14 वारं, नवपञ्चवारं। प्रायः एतादृशस्थलेषु नवपञ्च इत्युक्ते नव इति संख्यायाः पञ्च इति संख्यया गुणनं भवति। तेन किं भवति? 45 45 इति अर्थलाभः स्यात्, परन्तु तथा न। तत्र नव च पञ्च च नवपञ्च इत्येवं रीत्या अस्माभिः अर्थः। नववारं पञ्चवारं च इति। 14 वारं ढक्कां ढक्कां नादयामास। किमर्थं? सनकादिसिद्धान् उद्धर्तुकामः ढक्कां ननाद। सनकादयः सिद्धाः महर्षयः मुनयः ये तपः आचरन्तः तान् उद्धर्तुकामः। एतत् शिवसूत्रजालं। तदेव किमित्युच्यते? शिवसूत्रजालं। तत् शिवसूत्रजालं विमर्शे व्याख्यानं करोमि इति। तदनन्तरं द्वितीयश्लोकः। अत्र सर्वत्र सूत्रेषु अन्त्यं वर्णचतुर्दशम्। अत्र सर्वत्र सूत्रेषु, अत्र इत्युक्ते माहेश्वरसूत्रेषु सर्वेषु अपि सूत्रेषु अन्त्यं वर्णचतुर्दशम्। तयुगुण् णकारः ऋक्ककारः इति एते 14 किमर्थम् उपदिष्टाः इति कृते धात्वर्थं समुपादिष्टं पाणिन्यादि इष्टसिद्धये। तत्र धातुनिमित्तम् एते उपदिष्टाः, पाणिन्यादीनाम् इष्टसिद्धये अपि एते उपदिष्टाः। एते के? सम्पूर्णमाहेश्वरसूत्राणि वा भवन्तु, तत्र अन्ते विद्यमान अनुबन्धाः वा भवन्तु, एतत् सर्वं किमर्थम् उपदिष्टम् इति पृष्टे धात्वर्थं। तत्र धातुः एकं प्रयोजनं, पाणिन्यादिमुनीनाम् इष्टसिद्धिः एकं प्रयोजनं। धात्वर्थं समुपादिष्टं पाणिन्यादि इष्टसिद्धये इति। धात्वर्थं नाम कः अर्थः? धातुरूपफलसिद्धये इत्येवं किल, अर्थशब्दस्य फलमित्यर्थः। अत्र धातुफलसिद्धये नाम कः अर्थः इत्युक्ते धात्वर्थं नाम धातुमूलकशब्दशास्त्रप्रवृत्त्यर्थम् इत्यर्थः। धातुमूलत्वेन आश्रित्य यत् शब्दशास्त्रं विद्यते तस्य शब्दशास्त्रस्य प्रवृत्तये इत्युक्ते पाणिनिव्याकरणस्य व्याकरणेन किं क्रियते? व्याकरणशास्त्रेण व्याकरणं क्रियते। व्याकरणं नाम प्रकृतिप्रत्ययविवेचनं कृत्वा कुत्र अन्ते परिसमाप्तिः? धातोः परिसमाप्तिः।
धातुपर्यन्तं यदि विवेचनं जातं तत्र भविता भवति इति भविता इति वदामः। भूधातोः उपरि तृच् प्रत्ययः भवति। भूधातुः विद्यते किल, तस्य कथं व्युत्पत्तिः इति पृच्छति वा? धातुपर्यन्तमेव। एवञ्च धातुमेव मूलत्वेन आश्रित्य एव शब्दशास्त्रम् अस्ति, ततोपि अतिक्रम्य न गच्छति। धातुमूलकशब्दशास्त्रं, तस्य शब्दशास्त्रस्य प्रवृत्तये एव एतानि माहेश्वरसूत्राण्यपि उपदिष्टानि, अन्ते विद्यमान अनुबन्धाः अपि उपदिष्टाः धातुमूलकशब्दशास्त्रप्रवृत्त्यर्थम्। अत एव अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः इत्युक्तं भाष्ये। इदानीं तत्र व्याकरणशास्त्रं कीदृशं धातुमूलकं, व्याकरणशास्त्रस्य प्रणयनाय माहेश्वरसूत्राणि तत्र विद्यमान अनुबन्धाश्च उपदिष्टाः इति इयं कारिका वदति। अनया कारिकया यः अर्थः सिद्धः तमेव अर्थं भाष्यकारः अपि वदति शब्दान्तरेण। कथं भाष्यकारः वदति? अनुबन्धकरणार्थः च वर्णानाम् उपदेशः। वर्णानाम् आ इ उ इति माहेश्वरसूत्रेषु वर्णाः उपदिश्यन्ते। पश्यन्तु, वर्णाः उपदिश्यन्ते, वर्णानां क्रमः उपदिश्यते, तदनन्तरम् अनुबन्धाः अपि उपदिश्यन्ते। किमर्थं वर्णाः उपदिश्यन्ते? वर्णाः न सन्ति वा? न वर्णज्ञानं नास्ति वा? वर्णज्ञानम् अस्ति, परन्तु अत्र यावन्तः वर्णाः सन्ति तदपेक्षया बहूनाम् अनेकेषां वर्णानां ज्ञानम् अध्येतुः अस्ति। स इज़ड् अपि जानाति, रा अपि जानाति, सर्वं जानाति सः। आ इ उ इत्यपि जानाति सः, परन्तु आ इ उ इति उपदिष्टे अध्येतुः कीदृशज्ञानं भवति? यद्यपि एतदतिरिच्य अनेके वर्णाः सन्ति, परन्तु एते एव आचार्यपाणिनेः इष्टाः इति, इष्टबुद्ध्यर्थं बहूनां वर्णानां ज्ञानमस्ति इति तान् सर्वान् अपि वर्णान् आदाय अत्र क्रीडनं मा कुरु, मम शास्त्रे एतावन्तः एते एव वर्णाः मम इष्टाः इति इष्टज्ञापनार्थं। क्रमः किमर्थम् इत्युक्ते अनेनैव क्रमेण प्रत्याहारादिभ्यः वर्णाः ज्ञेयाः। अनुबन्धः किमर्थः? प्रत्याहारं तावत् मम अपेक्ष्यते, प्रत्याहारम् आश्रित्य एव व्याकरणं भवति। अनुबन्धकरणार्थः च वर्णानाम् उपदेशः। अनुबन्धानाम् उपदेशः इति न उक्तम्, अनुबन्धकरणार्थः। किञ्च पश्यतु, प्रत्याहारार्थं किम् अपेक्षते? अनुबन्धाः अपेक्ष्यन्ते। इत्युक्ते न ख न च इति केवलम् अनुबन्धानाम् उपदेशः भवति वा? उपदिश्य वर्णान् उपदिश्य तदनन्तरमेव किं वदति? एते अनुबन्धाः। उपदेशं विना किं न वक्तुं शक्नोति? अन्ते विद्यमान हलां तावत् इत्संज्ञा भवति इति वक्तुं न शक्नोति। अन्तः नाम कुत्र विद्यमानः अन्तः? अन्त्यः इति पृच्छेत्। एवञ्च उपदेश अनन्तरमेव उपदेशे विद्यमानानाम् अन्त्यानां हलाम् इति वक्तुं शक्नोति। महाभाष्ये आगच्छति एतत् सर्वम्। अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः इति भाष्ये। अनुबन्धकरणार्थं तत् पुनः नागेशः वदति, अत्र करणशब्दप्रयोगेन अनुबन्धानां साधित्वं सूचितम्। इत्युक्ते अनुबन्धः नाम इत्संज्ञकाः अनुबन्धाः इति वयं वदामः। इत्संज्ञकानां वर्णानाम् अनुबन्धाः इति नाम अवगमार्थं वदामि। तत् त्यजतु। अनुबन्धः इति शब्दः विद्यते किल, अस्माभिः तावत् रूढ्या अर्थः स्वीक्रियते। अनुबन्धः नाम इत्संज्ञकः इति, तदस्तु नाम, परन्तु अवयवार्थं पश्य। अनुबन्धशब्दस्य अवयवार्थः कः इत्युक्ते पश्चात्, अनु नाम पश्चात्,
बन्धः इत्युक्ते तत्र योजितः इत्यर्थः। अनुबन्धः पश्चात् योजितः। अयं कनिष्ठः इत्युक्ते तस्मादपेक्षया पूर्वः कश्चन विद्यते इति ज्ञायते किल। तद्वत् ककारः अनुबन्धः इत्युक्ते ककारापेक्षया पूर्वत्र केचन वर्णाः भवन्ति, केचन वर्णाः भवेयुः इति ज्ञायते। अत एव पश्यतु नागेशः कथं पठति, महाभाष्यं कथं वर्णशः पदशः स्वीकृत्य तस्य कः अर्थः इति निश्चित्यैव उपरि पठति नागेशः। अनुबन्धार्थः अनुबन्धार्थश्च वर्णानाम् उपदेशः इति वक्तुं शक्नोति भाष्यकारः। तथा न वदति अनुबन्धकरणार्थः इति। अनुबन्धத்துக்காக சொன்னார்ரா, अनुबन्धமாக பண்றதுக்காக சொன்னார்ரா। करणशब्दस्य பண்றது इत्यर्थः। एवञ्च ककार अयुन् इत्यत्र नकारं ऋलुक् इत्यत्र ककारम् इति एतान् पश्चाद्योजितान् कर्तुं वर्णान् उपदिशति, माहेश्वरसूत्राणि उपदिशति। तर्हि एतेषु इत्युक्ते अयुन् नकारे ऋलुक् इत्यत्र एतेषु पश्चाद्योजितत्वं सिद्ध्येत्। एतेषु पश्चाद्योजितत्वं कदा सिद्ध्येत्? ततः पूर्वत्र केषुचित् वर्णेषु उपदिष्टेषु एव। वदति करणशब्दप्रयोगेन अनुबन्धानां साधित्वं सूचितम्। एतदपेक्षा अयं कनिष्ठः इत्युक्ते कथन पृच्छति अस्मै तावत् वधूः दीयताम् इति, नो अयं कनिष्ठः इत्युक्ते कः अर्थः? एतदपेक्षा आदिः अग्रजः विद्यते इत्यर्थः। तद्वत् तत्करणञ्च उपदेशकर्तृकर्तृकमेव। तत्करणम् अनुबन्धान् साधीन् कुरु इत्युक्ते अनुबन्धान् साधीन् कर्तुं कः शक्नोति इत्युक्ते यः उपदेशकर्ता स एव एतत् कर्तुं शक्नोति। कः उपदेशकर्ता? अयुन् इत्यत्र नकारस्य ऋलुक् इत्यत्र ककारस्य एतेषां सर्वेषामपि उपदेशकर्ता कः? महेश्वरः। स एव अनुबन्धान् एतान् नकारादीन् अनुबन्धान् करोति इत्युक्ते तान् साधीन् करोति। तान् साधीन् कर्तुं कः शक्नोति? उपदेशकर्ता एव, तत्रापि कर्ता। तत्करणञ्च इत्युक्ते पश्यतु नकारादिषु अनुबन्धत्वकरणं, नकारादिषु अनुबन्धत्वसम्पादनं कीदृशम् इत्युक्ते उपदेशकर्तृकर्तृकम्। उपदेशस्य यः कर्ता महेश्वरः स एव आदिवर्णानामपि कर्ता इत्युक्ते आ इ उ इत्येतत् सर्वमपि महेश्वरः एव उपदिष्टवान्। न इति तदपि महेश्वरः उपदिष्टवान्। अन्यथा केवलं नक् ङच् इत्येव सः उपदिष्टवान् इति कश्चन भ्राम्येत। अतः एवं वदति। प्रत्यासत्तेः किम्? उपदेशकर्ता यः स एव आदिवर्णान् उपदिशेत् इत्यत्र कः नियमः? उपदेशकर्ता तावत् न क इत्यादीन् उपदिष्टवान्, आदिवर्णान् तावत् अन्यः कश्चन आगत्य उपदिशति। तथा न सम्भवति वा? प्रत्यासत्तिन्यायं पश्य। प्रत्यासत्तिन्यायः नाम कः? इदानीं न क ङ च इत्यादीन् अनुबन्धान् कश्चन उपदिष्टवान्। कः? महेश्वरः उपदिष्टवान् इति सूच्यते। तान् साधीन् कर्तुं कश्चन तत्र तदपेक्षया आदिभूतान् अकार इकार उकारादीन् कश्चन उपदेशेत् इत्युक्ते इदानीं नकारस्य कः उपदेष्टा? महेश्वरः। प्रत्यासत्तिन्यायेन स एव उपदेष्टा भवतु। एवं तावत् किञ्चित् कार्यं साधयितुम् आपणं गच्छसि, तव भ्राता दूरवाणीं कृत्वा एतद् हवनसामग्रीमपि स्वीकृत्य आगच्छ इत्युक्ते किमर्थं त्वां वदति सः इत्युक्ते प्रत्यासत्तिः। यद्यपि 9 वादने जाते
आपणार्थं गमिष्यसि एतदपि कुरु इति सः वदति तदेव किल अतः प्रत्यासत्तिन्यायः प्रत्यासत्तिकारणात् हेतौ पञ्चमी स एव कर्ता तेन तद्व्यतिरिक्तस्य सर्वस्य अनादित्वं सूचितम् तद्व्यतिरिक्तस्य आयि उ इत्यादि व्यतिरिक्तस्य सर्वस्यापि आदित्वं न भवति कुत्र आदिरन्तेन सहेता इत्यत्र आदिशब्देन पश्यतु तत्र एवं वदामि अन्त्येन इत्यत्र अन्तशब्देन अथवा अन्त्यशब्देन न क ङ च इति एते ग्राह्याः यदि अन्तशब्देन अन्त्यशब्देन एते ग्राह्याः तर्हि आदिशब्देन के ग्राह्याः आ इ उ इत्यादयः तर्हि आ इ उ इत्येतेभ्यः अन्ये ये सन्ति न क ङ ते सदा कथं भवेयुः अनादयः एव भवेयुः कस्यचित् एवं यथा वा आदित्वम् अन्त्यत्वम् इति एतत् सर्वं तावत् सावधिकं सापेक्षिकं किल यथा वा वयं कदाचित् अकारम् आदिं स्वीकुर्मः इन् प्रत्याहारे इकारम् आदिं स्वीकुर्मः यवरट् लन् इत्यत्र तत्र यण् इत्यत्र यकारम् आदिं स्वीकुर्मः वल् इत्यत्र वकारम् आदिं स्वीकुर्मः तद्वत् कुत्रचित् अयुवुन् इत्यत्र नकारः आदिः भवतु इति चेत् न तद् तेन तद्व्यतिरिक्तस्य इत्युक्ते आ इ उ इति एतद्व्यतिरिक्तस्य सर्वस्य अनादित्वं सूचितं सर्वस्यापि आदित्वं न इति तदेव अनुबन्धानाम् आदित्वं कदापि न भवति तदनन्तरं किञ्चित् व्याख्याति तदनन्तरं मूलरीत्या एव गच्छामः अत्र सनकाद्युद्धरणेच्छया अस्य ब्रह्मोपदेशरूपत्वं सूचितम् एवञ्च ब्रह्मराशिः इति उक्तवान् किल सनकादीनाम् उद्धारः किं व्याकरणशास्त्रं पठित्वा सनकादीनाम् उद्धारः भवति वा तथा न तर्हि सनकादीनाम् उद्धरणार्थम् एतद् उपदिष्टवान् इत्युक्ते तत्र एतद्द्वारा ब्रह्मोपदेशः कृतः अयूण् इत्यादि द्वारा ब्रह्मोपदेशः कृतः ब्रह्मोपदेशः उपनयनमिति न अर्थः परब्रह्मणः तत्त्वम् उपदिष्टं किं नाम ब्रह्म इति तत् तर्हि तादृश अर्थसमर्पकं स्यात् एतत् सर्वमपि सूत्रम् अत एव नन्दिकेश्वरकाशिकायां व्याकरणरीत्या किमपि वर्णनं नास्ति आ इत्युक्ते ब्रह्म इ इत्युक्ते माया इत्येवं आ इ इति अनयोः योगेन किम् उ इति एवं रीत्या उक्तं विद्यते नाहं परिहसामि वदामि अत्र सनकाद्युद्धरणेच्छया अस्य ब्रह्मोपदेशरूपत्वं सूचितं ब्रह्मोपदेशत्वम् एवञ्च ब्रह्म एव माहेश्वरसूत्रद्वारा उपदिश्यते इत्युक्ते यत् ब्रह्म उपदिशति तत् श्रुतिरेव भवितुमर्हति एवञ्च अयून् इत्येतत् सर्वं श्रुतिरेव तच्च श्रुतित्वाभावे न सङ्गच्छते श्रोतव्यः श्रुतिवाक्येभ्यः इत्युक्तेः श्रोतव्यः श्रुतिवाक्येभ्यः ब्रह्म श्रोतव्यं कस्मात् श्रुतिवाक्यात् श्रोतव्यं ब्रह्मतत्त्वं किम् इति जिज्ञासायां श्रुतिवाक्यात् ब्रह्मतत्त्वं ज्ञेयम् अस्माकं वाक्यात् न इति अस्ति एवञ्च सनकादिभ्यः ब्रह्मोपदेशं कर्तुम् एतद् उपदिष्टवान् इत्युक्ते एतत् किं भवितुमर्हति श्रुतिरेव भवितुमर्हति அவர் அவ்வளோ உள்ள போய் கரைச்சி விடுவார்ரா அவர் விடமாட்டார் நாகேஷர் इत्युक्ते ऋक्तन्त्रव्याकरणे शाकटायनोऽपि इदम् अक्षरच्छन्दः वर्णशः समनुक्रान्तं यथा आचार्याः ऊचुः ब्रह्मा यथाचार्या ऊचुः ब्रह्मा बृहस्पतये प्रोवाच यथा आचार्याः ऊचुः अदूर तनिया वच्चुको ब्रह्मा बृहस्पतये प्रोवाच बृहस्पतीन्द्राय ऋक्तन्त्रव्याकरणम् इति एकं तत्र शाकटायनः
सः किं वदति इदम् अक्षरच्छन्दः इदं तावत् अक्षरवेदः इति वदति छन्दः नाम वेदः इदम् अक्षरच्छन्दः वर्णशः समनुक्रान्तं वर्णशः एकैकः अपि वर्णः वर्णक्रमे आ इति उपदिष्टम् उ इति उपदिष्टम् एवं च वर्णशः सम अनुक्रान्तं विद्यते किम् अनुक्रान्तं विद्यते इदं वर्णच्छन्दः अक्षरच्छन्दः यथा आचार्याः ऊचुः इत्युक्ते आचार्याः अवदन् इति अयं वदति शाकटायनः ब्रह्मा बृहस्पतये प्रोवाच ब्रह्मा कस्मै उपदिदेश बृहस्पतये बृहस्पतिः इन्द्राय प्रोवाच इन्द्रो भरद्वाजाय इन्द्रः भरद्वाजं प्रति भरद्वाजः ऋषयः ब्राह्मणेभ्यः तं खल्विमम् अक्षरसमाम्नायमित्याचक्षते तं खलु इमम् अक्षरसमाम्नायः पुल्लिङ्गः अतः तं खलु इमम् इति पुल्लिङ्गशब्दः विधेयानुरोधेन तं खल् विमम् अक्षरसमाम्नायम् आचक्षते न भुक्त्वा न नक्तं प्रब्रूयात् ब्रह्मराशिः वेदः इति कारणात् न भुक्त्वा ब्रूयात् भोजनानन्तरं तावत् न एतद् वदेत् न नक्तं रात्रौ न वदेत् न भुक्त्वा न नक्तं प्रब्रूयात् किमर्थं ब्रह्मराशिः इति हेतोः ब्रह्मराशिः इति तत्र ब्रह्मराशिः न ब्रूयात् इत्युक्ते अन्वयः न भवति ब्रह्मराशिम् इति तदनन्तरं ब्रह्मराशिम् इति शोधयेत् कश्चन तन्न ब्रह्मराशिं न ब्रूयात् इति न लाङ्गान्वयं ब्रह्मराशिरित्यस्य ब्रह्मप्रतिपादकः वर्णराशिरित्यर्थः ब्रह्मणः राशिः इत्युक्ते एकैकः अपि वर्णः एकं ब्रह्म तर्हि माहेश्वरसूत्रेषु ब्रह्म तावत् अनेके ब्रह्माणि उपदिष्टानि इति कश्चन वदेत् तथा न ब्रह्मराशिः इत्यत्र ब्रह्मप्रतिपादकः वर्णराशिः इत्यर्थः तत्त्वं च नन्दिकेश्वरकृतकाशिकायां स्पष्टम् एवं च अदु माहेश्वरसूत्रத்தை तूकि एत्ति उच्चार अत एव वृत्तिसमवायार्थो वर्णानाम् उपदेशः कर्तव्यः इति भाष्ये उक्तं तत्र वृत्तिसमवायार्थः ஒரு शब्दம் போட்டிருக்கார் भाष्यकार என்னடா இந்த மனுஷன் वृत्तिसमवायार्थः इत्युक्ते वृत्त्यर्थः समवायार्थश्च इत्यर्थः किमर्थं माहेश्वरसूत्राणि उपदिष्टानि वृत्त्यर्थम् उपदिष्टानि वृत्तिः नाम का प्रवृत्तिः एवं च प्रवृत्त्यर्थं वर्णानाम् उपदेशः वृत्तिसमवायार्थो वर्णानाम् उपदेशः कर्तव्यः इति भाष्ये पाणिनेः लाघवेन शास्त्रप्रवृत्तिफलकः वृत्त्यर्थः इत्युक्ते वृत्तिः अर्थः यस्य सः वृत्त्यर्थः वृत्तिः नाम प्रवृत्तिः एव फलम् इत्युक्ते माहेश्वरसूत्राणि यदि न भवेयुः तर्हि व्याकरणशास्त्रे पाणिनिः अक् इति वदति अच् इति वदति अप् इति एतत् सर्वं श्रुत्वा टेक्निकल् टर्म्स् सः वदति इत्युक्त्वा छात्राः किं तत्र अन्यत्र किं पलायनं कुर्युः अन्ये यदि माहेश्वरसूत्रम् उपदिष्टं तर्हि प्रवृत्त्यर्थं तावत् शीघ्रं प्रवर्तन्ते ते एवं च वृत्तिः नाम प्रवृत्तिः नाम सुखेन प्रवृत्तिः सुखप्रवृत्तिः एव फलं कस्य फलं माहेश्वरसूत्र उपदेशस्य वृत्त्यर्थः पाणिनेः लाघवेन शास्त्रप्रवृत्तिफलकः अवगतं वा यः समवायः तदर्थं किं करोति वृत्त्यर्थः समवायः लाघवेन प्रवृत्त्यर्थं किं करोति समवायं करोति समवायः नाम कः कयाचित् आनुपूर्व्या वर्णानां पठनमेव समवायः
समवायः वर्णानां क्रमेण सन्निवेशः। प्रथमम् अकारः भवतु, आकारं त्यज। द्वितीयं तावत् इकारः भवतु, ईकारं त्यजतु। उकारः भवतु, ऊकारं त्यजतु। एकः भङ्गः भवतु, छेदः भवतु, अयि उन् इति। ऋलुक् ऋकारः भवतु, लुकारः भवतु। पश्यतु, कुत्रचित् सूत्रे एक एव वर्णः, कुत्रचित् सूत्रे द्वौ वर्णौ, कुत्रचित् त्रयः वर्णः। समानतया अस्ति वा तत्र? न, कुत्रचित् चत्वारः वर्णाः, याव रट् इति त्रयः, लन् ञमगणनम् इत्यत्र पञ्चवर्णाः इत्येवं बहुधा विद्यते। एवञ्च स एव समवायः नाम सन्निवेशः। शास्त्रप्रवृत्ति पश्यतु, पाणिनेः लाघवेन शास्त्रप्रवृत्तिफलकः यः समवायः इत्युक्ते वृत्तये यः समवायः, वृत्तिसमवायः. இந்த விருத்திசமவாயம் நிறைய விதமாக அர்த்தம் பண்ணிருக்கா. இந்த இது இப்படி இவர் இங்கே பண்ணிருக்கார். சரியா? விருத்தியர்த்தா சமவாயம் அப்படியும் பண்ணியிருக்கா. விருத்தயே யः समवायः कः समवायः? कयाचित् आनुपूर्व्या वर्णानां पाठः, वर्णानां क्रमेण सन्निवेशः, तदर्थः एव उपदेशः। वृत्तिसमवायार्थः वर्णानाम् उपदेशः। उपदेशः वृत्तिसमवायार्थः उपदेशः। वृत्तिसमवायः अर्थः यस्य सः, यस्य उपदेशस्य अर्थः प्रयोजनं वृत्तिसमवायः एव। वृत्तिसमवायः नाम कः? सुखेन शास्त्रे प्रवृत्तये वर्णानां केनचित् प्रकारेण उपदेशः आवश्यकः। एवञ्च तादृश उपदेशार्थमेव माहेश्वरसूत्रोपदेशः इति तदर्थः। तदर्थः इत्युक्ते वृत्तिसमवायार्थः वर्णानाम् उपदेशः इत्यस्य तद एवमर्थः। न च अनादिप्रत्याहारद्वारा शास्त्रप्रवृत्त्यर्थः। एवञ्च अयम् उपदेशः पाणिनेः अन्यकृतः इति स्पष्टमेव उक्तम्। अनन्तरं पश्यामः वा? श्रीगुरुभ्यो नमः।